Asmin duratmani surani bale jadevya Tam tushtuvuh pranatinam prasirodharam sa Madhvi praharsha pulakodgama charu deha Devyaya yadatam idam jagadatma sekhya Nishesha deva gana sekhti samuha murtya Tam ambikam akhila deva maharshi purjyam Bhaktyanatasma vidadhatu subhani sanaha Yasya prabhava matulam bhagavananto Brahmaharascha nahi vaktu malam balamcha Sachindika akhila jagat paripalanaya Nasaya cha asubhavayasya matim karodu Yasrihi swayam sukrutinam bhavaneshva lakshmihi Papatmanam krutadhyam hrudayeshu buddhihi Sreddhasatam kulajana prabhavasya lajja Tam tvam natasma paripalaya devi visvam Kim varnayama tava rupama chintyam etat Kim chati viryam asurakshaya kari bhuri Kim chahaveshu charitani tavatiyani Sarveshu devya suradeva ganadikeshu Hedus samasta jagatam trigunati doshaihi Nagnaya se hariharadi dhirapya para Sarvasraya akhilamidam jagadam sabhutam Amyakrutahi parama prakritistvamadhyya Yasya samasta surata samudhiranena Truptim prayati sakaleshu makheshu devi Svahasi vai pitruganasya cha trupti hetuhu Uccharya setvamata eva janai swadhacha Ya mukti hetu ravi chintya mahavratatvam Abhyasya se suniyatendriya tatva sarayhi Mokshati virmuni virasta samasta doshaihi Vidyasi sa bhagavati paramahi devi Shabdatmikasu vimalagya jusham nidhanam Udgitaramya padapatavatam cha samnam Devitrayi bhagavati bhava bhavanaya Vartasi sarva jagatam paramartihantri Medhasi devi viditakila shastra sara Durgasi durga bhava sagara naurasanga Sri kaita bari hridayaika krutadivasa Gauritva meva shashi mauli krita pratishtha Ishat sahasa mamalam paripurna chandra Bimbanukari kanakottama kantikantam Atyadbhutam prahritamattarushatathapi Vaktram vilokya sahasa mahishasurena Drishtvatu devi kupitam bhrukutikaralam Udhyaccha sangha sadrusaccha viyanna sadhyaha Pranan mumocha mahishasatadativa chitram Vaijivya dehi kupitantaka darshanena Devi prasida paramabhavadi bhavaya Sadhyo vinasayasi kopavati kulani Vijnatametadadhunaiva yadastvametad Nitambalam subipulam mahishasurasya Te sammata janapadeshu dhanani tesham Te shamya samsinacha sidati bandhu vardaha Dhanyasta eva nibhrutatmaja vrityadara Esham sada hridayada bhavati prasanna Dharmyani devi sakalani sadaiva karma Yachyadrutaha pratidinam sukruti karoti
स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदानमुदेवितेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि कात्मजन्या सर्वोपकारकरणाय सदाग्रचित्ता येभिर्हतैर्जगदुपैति सुखं तदैते कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवती प्रकरोति भस्म सर्वासुरा नरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूत इत्थं मतिर्भवति तेष्वहितेषु सात्मी खड्गप्रभानिकरविस्फुरणैस्ततोऽग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंसुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् धृवृत्तवृत्तशमनं तव देवि शीलम् रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणा वैरिष्वपि प्रकटितैव दयात्वयेत्थम् येनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यनिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन प्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते ॐ शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च राज्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ॐ ह्रीं श्रीं ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः शिरसैः दिव्यैः धूपैः सुधूपिता प्राह प्रसादसुमुखे समस्तान् प्रणतान् सुरान् ॐ देव्युवाच प्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितम् ॐ देवावोचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुः अस्माकं महिषासुरः यदि चापि वरो देयः त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वं नो हिंसेता परमापरः यश्च मर्त्यः स्तवैरेभिः त्वां स्तोष्यत्यमलानने तस्य वित्तद्रिविभवैः धनदारादिसम्पदाम् वृद्धये स्मर्तसन्नात्मं भवेदा सर्वदाम्बिके ॐ ह्रीं श्रीं ऋषिरुवाच इति प्रसादिता देवैः जगतोऽध्येतदात्मनः तदेत्युक्त्वा भद्रकाली बहूवान्तर्हिता नृप इत्येतत्कथितं भूपा सम्भूता सा यथा पुरा
देवी देव शरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् पदाय दुष्ट दैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानाम् उपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ इति श्रीमार्कण्डेय पुराणे सावल्लिके मन्वन्तरे देवीमाहात्म्ये चतुर्थोऽध्यायः।